नमो वेदात्मकाय वेंकटेश्वराय तिरुमल तिरुपति देवस्थान द्वारा निर्वहिंपबड़ुतुन्नटुवंटि वेद विश्वविद्यालयंलोनी ध्यानाराम प्रांगणंलो उमा महेश्वर स्वामी सन्निधिलो मनमंदरं उन्नां श्री वेंकटेश्वर भक्ति चैनल प्रेक्षकुलकंदरिकी कूडा ఈ రుద్రాభిషేక కార్యక్రమంలోనికి స్వాగతం పలుకుతూ ఉన్నాం. అనేక మంది దేవతలు అనేక రకాలైనటువంటి ఆరాధనా విధానాలు, పూజలు, వ్రతాలు, దానాలు, హోమాలు, యజ్ఞాలు, యాగాలు, అభిషేకాలు ఎన్నో ఉన్నాయి మనం ధర్మ మార్గాన నడవటానికి. ఈ మిగతా ఉన్నటువంటి క్రియాకలాపం అంతా కూడా ఒక ఎత్తు, రుద్రాభిషేకం ఒక ఎత్తు, ఇది ఒక్కటే ఒక ఎత్తు. దీంట్లో మిగతా వాటిలో లేనటువంటి కొన్ని విశేష గుణాలు ఉన్నాయి, వాటి గురించి మనం తెలుసుకునే ప్రయత్నం చేద్దాం. జీవితంలో ప్రతి ప్రాణి కోరేటటువంటిది సుఖం. ఆ సుఖం కూడా శాశ్వతంగా ఉంటే మరీ మంచిది. ఆ శాశ్వతమైనటువంటి సుఖం ఆత్మతత్వ జ్ఞానం ద్వారానే లభిస్తుంది మనకు. ఆత్మ నిర్గుణుడు, నిర్వికారుడు. ఆయనకి ఒక రకమైనటువంటి రంగు, రుచి, ఆకారము ఇటువంటివి ఏవి ఉండవు. ఆ నిర్గుణమైనటువంటి, నిరాకారమైనటువంటి పరమాత్మను ధ్యానించాలి అని అంటే దానికి ఏం కావాలి? చిత్తశుద్ధి కావాలి. ఆ చిత్తశుద్ధి ఎలా వస్తుంది? ఈ వ్రతాలు, పూజలు ఇవన్నీ చేసినందువల్ల వస్తుంది. కనుక ఈ వ్రతాలు, పూజలు ఇవన్నీ చేసి చిత్తశుద్ధిని సంపాదించి ఆ చిత్తశుద్ధి ద్వారా జ్ఞాన వైరాగ్యములను పొంది చివరికి మోక్షాన్ని పొందగలుగుతాడు మనుష్యుడు. అయితే ఇక్కడ నిర్వికారమైనటువంటి, ఏ కరచరణాది అవయవములు లేనటువంటి ఆత్మతత్వాన్ని ధ్యానించటం అనేటటువంటిది కష్టం. అందుకనే మన దేవతామూర్తులకు మనం నాలుగైదు రకాల శిరస్సులు, కిరీటాలు, ఆభరణాలు, ఆయుధాలు ఇవన్నింటినీ కూడా కల్పించి ఆ దేవతలందరినీ కూడా సమస్త గుణోపేతులుగా మనం పూజిస్తూ ఉంటాం. కానీ ఇక్కడ చూస్తే ఈ శివయ్య కేవలం ఒక శిల మాత్రమే. కాళ్ళు, చేతులు, తల ఏమీ కనపడవు. అంటే ఆత్మతత్వానికి దగ్గరగా ఉండేటటువంటి మూర్తి ఇది అన్నమాట. నిర్వికారమైనటువంటి, నిరాకారమైనటువంటి మూర్తి అన్నమాట. ఈ మూర్తి యొక్క ఆరాధన మనం చేసినట్లయితే ఆ మోక్షానికి అత్యంతం దగ్గర కాగలుగుతాం మనం. కనుకనే ఈ శివుని యొక్క అభిషేకాన్ని ఉభయప్రదం అని చెప్పి అంటారు. అంటే ఇహలోకంలో ఉండేటటువంటి మన కోరికలన్నింటినీ నెరవేర్చి మనల్ని కాపాడటం, తరువాత మనకు మోక్ష సుఖాన్ని అందించడం, ఈ రెండు రకాలైనటువంటి వరములను శివయ్య మనకు ప్రసాదిస్తాడు. ఆయన్ని భక్తితో అభిషేకించి చరితార్థులమవుదాం. ఓం ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. గణానాంత్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిః సీద సాదనం శ్రీమహాగణాధిపతయే నమః. ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతీ ధీనామవిత్రియవతు శ్రీమహాసరస్వత్యై నమః. ఓం తత్సవితుర్వరేణ్యం భర్తో దేవస్య దేవి
ముహూర్తే శ్రీ మహావిష్ణురాజ్ఞ ప్రవృత్తమాన ద్వితీయ పరార్థే వేదవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలస్య ఆగ్నేయ ప్రదేశే పుష్టాకావేర్యోహమిధ్య ప్రదేశే ధ్యానారామే శ్రీ ఉమామహేశ్వర స్వామి దేవత బ్రాహ్మణ హరిహర గురు చరణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంతమానేన భవనామ సంవత్సరే దక్షిణాయనే శరద్రుతౌ కార్తీక మాసే శుక్లపక్షే ద్వితీయాయ స్థిరవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ హేమంగుణ విశేషణ విశిష్టాయాం శుభతిథౌ శ్రీ పరమేశ్వర ప్రీత్యర్థం సంకల్పం అందరం కలిసి చెప్పుకుందాము. శ్రీ ఉమామహేశ్వర ప్రసాదేన శ్రీ ఉమామహేశ్వర ప్రసాదేన సర్వేషాం భక్తజనానాం సకలాపతు నివృత్తిపూర్వకం సమస్త సాంక్రామిక రోగోపశాంత్యర్థం చింతిత మనోరథ సిద్ధ్యర్థం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష పురుషార్థ సిద్ధ్యర్థం ఆస్తికజనానాం స్వధర్మ తత్పరతా సిద్ధ్యర్థం స్వకర్తవ్య నిరతానాం అధికారిణాం సకల కార్యేషు సమస్త ప్రతిబంధక నివృత్త్యర్థం అనేక జన్మ అనుభూయమాన తాపత్రయ నివృత్త్యర్థం సకల విధ శత్రువినాశద్వారా అఖండ భారత పునర్నిర్మాణార్థం ఏతద్దేశే సర్వథా ధర్మ పరిపాలన ప్రాప్త్యర్థం తిరుమల తిరుపతి దేవస్థాన ద్వారా లోక కళ్యాణార్థం సంకల్పితాయాం కార్తీక మాస అభిషేక దీక్షాచర్యాయాం ద్వితీయ లఘున్యాసపూర్వకం రుద్రాభిషేకం కరిష్యామహే అతాతో రుద్రస్థానార్చనాభిషేక విధివ్యాఖ్యాస్యామః ప్రజననే బ్రహ్మాతిష్ఠదు పాదయోర్ విష్ణుస్తిష్ఠదు హస్తయోర్ హరస్తిష్ఠదు బాక్వోర్ ఇంద్రస్తిష్ఠదు జఠరే అగ్నిస్తిష్ఠదు హృదయే శివస్తిష్ఠదు కంఠే వసవస్తిష్ఠందు వక్త్రే సరస్వతీ తిష్ఠదు నాసికయోర్వాయుస్తిష్ఠదు నయనయోశ్చంద్రాదిత్యౌ తిష్ఠేతాం కర్ణయోరశ్వినౌ తిష్ఠేతాం లలాటే రుద్రాస్తిష్ఠందు మూర్ధ్యాదిత్యాస్తిష్ఠందు శిరసి మహాదేవస్తిష్ఠదు శిఖాయాం వామదేవస్తిష్ఠదు పృష్ఠే పినాకీ తిష్ఠదు పురదశూలీ తిష్ఠదు పార్శ్వజో శివాశంకరౌ తిష్ఠేతాం సర్వతో వాయుస్తిష్ఠదు తదోబహిస్సర్వతోగ్నిర్జ్వాలామాలా పరివృతస్తిష్ఠదు సర్వేష్ంగేషు సర్వాదేవతా యథాస్థానం తిష్టందు మాం రక్షందు యజమానకం రక్షందు అగ్నిర్మే వాచి స్థిరత ఇది యథాలింగమంగాని సంమృశ్య ఓం అగ్నిర్మే వాచి శ్రితః వాగ్హృదయే హృదయం మయి అహమమృతే అమృతం బ్రహ్మణి
वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि यशो मे श्रोत्रे श्रिताः श्रोत्रकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओथिभिः मे शरीरे श्रिता शरीरकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वा वृधा नः अन्तस्तिष्ठत्वमृतस्य गोपाः कलशस्य मुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्पृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा अर्ग्वेदोध यजुर्वेदस्सामवेदोऽक्यथुर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः ॐ आकलशेषु धावति पवित्रे परिशुच्यते मुक्तैर्यज्ञेषु वर्धते आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापोमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवरापवो गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु श्री उमामहेश्वर पूजार्थं कलशोदकेन पूजा द्रव्याणि संप्रोक्ष्य देवं आत्मानं च संप्रोक्ष्य ओम सद्यो जातं प्रपद्यामि आसनं समर्पयामि सद्यो जाता जवै नमो नमः पाद्यं समर्पयामि भवे भवेनाति भवे भवस्वमां अर्घ्यं समर्पयामि भवोद्भवाय नमः आजमनीयं समर्पयामि वामदेवाय नमः स्नानं अथ पञ्चामृतस्नानम् ॐ आप्याय स्वसमेतुते विश्वतः सोमवृष्णियम् भवाराजस्य सङ्गते क्षीरेण स्नपयामि ॐ दधिक्रामुण्णो अकार्षं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरप्रणायोगुं श्रितारिषत् स्नपयामि ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत् पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि ॐ मधुरातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनकभुतोषसि मधुमत्पार्थिवपुरजः मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमानुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि ॐ
शर्करा अभवन्त शर्कराणां शर्करत्वं वज्रो वै शर्करा पशुरग्निर्यच्छर्कराभिरग्निं परिमिनोति वज्रेणैवास्मै पशून् परिगृह्णाति शर्करयास्तपयामि ॐ याः फणिर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन् ब्रह्मतः रोदकेन स्नपयामि अथ शुद्धोदकस्नानम् ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः शरीरिव मातरः तस्मा अरङ्गमाम भो यस्य क्षया यजिन्वथा आपो जनयथा च नः स्थिरुद्धस्य प्रश्नस्य अनुष्टुप् छन्दः अघोर ऋषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निकृतचरमायामिष्टकायागं सदरुद्रीये जपाभिषेके विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एकागायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमेश्वर ऋषिः श्री उमामहेश्वरप्रसादसिद्ध्यर्थे जपाभिषेके विनियोगः ॐ नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः वयोभवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः नमश्चङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः मयस्कराय च निरूढपसुबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः नमश्चम्भवे च अग्निहोत्रात्मने हृदयाय नमः वयोभवे च दर्शपूर्णमासात्मने शिरसे स्वाहा नमश्चङ्कराय च चातुर्मास्यात्मने शिखायै वषडो मयस्कराय च निरूढपसुबन्धात्मने कवचायहुं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषडु शिवतराय च सर्वकृत्वात्मने अस्त्राय भटु भूर्भुवस्वरोपितदिग्बन्धः ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमा विस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्रदोकमीशमरिसं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सिरसिद्धये धृतिपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचाभासमानाभुजङ्गैः कण्ठे कालाः कपृद्धाः कलितशिशिकलाश्चन्दकोदण्डहस्ताः चक्षा रुद्राक्षभूषाः प्रणतभयहराश्चाम्भवा मूर्तिभेदाः रुद्रास्त्रीरुद्रसोक्तप्रकटतिविभवा नः प्रयच्छन्तु सौख्यम् ॐ शञ्च मे वजश्च मे प्रियञ्च मे लुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे फलश्च मे द्रविणञ्च मे ग्रन्था च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवित्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे भयश्च मार्तञ्च मे मृतञ्च मे धक्ष्मञ्च मे नामयश्च मे दीर्वाटुश्च मे दीर्घाय पञ्च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषात मे सुजनं च मे ॐ नमो भगवते रुद्राय ॐ नम नमस्ते रुद्रमञ्जवभूतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां वदते नमः यात इष शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातमतया नो रुद्रमृडया याते रुद्रशिवा तनोरघो रापापकाशिनी तया नः सर्वभाषन्तमया गिरिषन्ताभिचाकशीः यामिषङ्गरिषन्तः सेभिभर्ष्यस्तवे शिवाङ्गिरत्रताम् कुर्वाहिं श्रीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् समनासत् अध्यवोचनधिवक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वाङ्गम्भयम् सर्वाश्चयातु धान्यः असौ यः साम्रो अरुणौतमभ्यस्व मङ्गलः ये चेमागुम् रुद्राभितो दिक्षुश्रुताः सहस्रतो वैशागुम्हेण ईमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उदैनम् गोपादृशन्नदृशन्नृतहार्यः उदैनम् विश्वाभूतानि स दृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवागसहस्राक्षाय मीढुषे असो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्चधन्वनस्त्वमभयोरार्त्रियोर्ज्या
यास्तुस्तुस्तकम सहस्राक्षसते निशील्यशल्याना मुखा शिवो न सुमनाभवा विज्यन्थरुःकपर्तिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतुर्मीहृष्टमहस्ते बभूवते धनुः तयास्मानुष्मदस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुखसे नमो बाहुभ्याम् तव धन्मने परिते धन्मनो हेतुरस्मान् वृणक्तु विश्वतः अथो येषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराज्ञकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय द्विषीमते पथीनाम् पतये नमो नमो बभ्रजाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्पाणाम् पतये नमो नमो भवस्य हेत्ये जगताम् पतये नमो नमो रुद्राय तदाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्यायमनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वानजाय कक्षाणाम् पतये नमो नमो भवन्तये वायवस्कृताय औषधीनाम् पतये नमो नमो घोषाया क्रन्दय देपत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः व्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिनेस्तेनानाम् पतये नमो नमो निषङ्गिनैषुमलेतस्कराणाम् पतये नमो नमो वञ्चदेवञ्चदेस्तायूनाम् पतये नमो नमो निचेरदेवचरायारण्यानाम् पतये नमो नमः श्रुकाभिभ्यो जिघागुम् सद्भ्योमुष्णताम् पतये नमो नमो शिवभ्यो रक्तञ्जरभ्यः प्रकृन्तानाम् पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः धन्वादिभ्यश्च भो नमो नम आधन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च भो नमो नम आशीरेभ्यश्च यानेभ्यश्च भो नमो नमः स्वभ्यो जाग्रद्भ्यश्च भो नमो नमः शिष्टद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च भो नमो नम उगणाभ्यश्रुगुम्हतेभ्यश्च भो नमो नमो वृत्सेभ्य वृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रथेभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेना भ्यश्च भो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो अर्धकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च भो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च भो नमो नमः मृगजभ्यः स्वनिभ्यश्च भो नमो नमः स्वभ्यश्वभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीष्टाय च नमो मेधुष्टमाय चेशमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवे चाचराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय चमस्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय चाशुरथाय च नमः शूराय चावभिन्दने च नमो वर्मिणे च वरोधिने च नमो भिन्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च
नमो दुंदुभ्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषंगिने चेषु त्रिमते च नमस्तीक्ष्णे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मध्याय च नमः काट्याय च रीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपादे च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च वसुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे दहनीयते च नमो वृक्षेभ्यो हरिभ्यो नमः स्थानाय नमः शम्भवे च मयोभवे च नमः शङ्कराय च नमः शिवाय च शुभतराय च नमः तीर्थ्याय च दशदक्षिणा दश प्रतिशीर्दशोदीर्दशोर्ध्वास्तेभ्यो नमस्ते नो वृणेन्दुरेयं विश्वो निश्चनो द्वेष्टदं भोजुम्भे दधामि त्रयमगन्धिराहेसुगन्धिं पुष्टिवर्धनम् रुरारुदमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ शान्ति शान्ति शान्तिः अग्नाशिषो सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वादेभिरागतम्
वाजश्च मे प्रथमश्च मे प्रेतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनोश्च मे चर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोपुंसि च मे शरीराणि च मे ज्येष्ठ्यञ्च महाधिपत्यञ्च मे मन्यश्च मे भामश्च मेमश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रथमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्याणञ्च मे सूक्तञ्च मे सुहृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथञ्च मरुद्धञ्च मरुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवित्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे रयश्च मर्दञ्च मे मृदञ्च मे यक्ष्मञ्च मे नावयच्च मे धीमातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सकृष्ट मे सपेदिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रञ्च माहोद्भिद्यञ्च मे रजिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षुतिश्च मे कूयवाश्च मे नञ्च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधू ष्टमे मसुराष्टमे प्रियङ्गवष्टमे रवष्टमे श्यामागाष्टमे नीवाराष्टमे अश्वाचमे मृत्तिकाचमे गिरयश्चमे प्रवदाश्चमे सृगताश्चमे वनस्पतयश्चमे हिरण्यञ्चमे यश्चमे शीर्षञ्चमे त्रिभुश्चमे श्यामञ्चमे लोहञ्चमे ग्निष्ठमापश्चमे वीरुधश्चमोषधयश्चमे कृष्णमत्यञ्चमे कृष्णमत्यञ्चमे ग्राम्याश्चमे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्चमे वित्तिश्चमे भूतञ्चमे भूतिश्चमे वसुतमे वसतिश्चमे कर्मचमे शक्तिश्चमे अर्थश्चमयेमश्चमैतिश्चमे गतिश्चमे अग्निश्च महिन्द्रश्च मे सोमश्च महिन्द्रश्च मे सविता च महिन्द्रश्च मे सरस्वती च महिन्द्रश्च मे भूषा च महिन्द्रश्च मे बृहस्पतिश्च महिन्द्रश्च मे मित्रश्च महिन्द्रश्च मे वरुणश्च महिन्द्रश्च मे त्वष्टा च महिन्द्रश्च मे धाता च महिन्द्रश्च मे विष्णुश्च महिन्द्रश्च मे शृणौ च महिन्द्रश्च मे मरुतश्च महिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महिन्द्रश्च मे अन्तरिक्षञ्च महिन्द्रश्च मे जौश्च महिन्द्रश्च मे इन्द्रश्च महिन्द्रश्च मे मूर्धा च महिन्द्रश्च मे प्रजापतिश्च महिन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे त्रिपतिश्च उपागुंसुश्च मेन्दर्यामश्च मैन्द्रवाजमश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मध्यैषमाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च मैन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे वाहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च युध्मश्च मे बहिश्च मे वेदिश्च मे धृष्याश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मोपराश्च मे धिषणे च मे द्रोणकलशश्च मे वायव्याश्च मे भूतभृच्च माधवनीजश्च मानीध्रञ्च मे हवृद्धानञ्च मे लोहाश्च मे सतश्च मे पुरोणाशाश्च मे पचदाश्च मे वभृतश्च मे स्वकाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे ऋतिश्च मे ऋतिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे ऋतुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रहन्तरे च मे यज्ञेन कल्पेता कृथाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे द्वित्यवाच्च मे द्वित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पृष्ठवाच्च मे पृष्ठौही च मोक्षा च मे वशाचमर्दभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां उपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पता दुःश्रोत्रं यज्ञेन कल्पतां मनोयज्ञेन कल्पतां वाग्यज्ञेन कल्पता आत्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पता
एकादशमे त्रिशतमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशतमे त्रयस्त्रिंशतमे चतुस्रष्टमे अष्टौतमे द्वादशतमे षोडशतमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वात्रिंशतमे षट्त्रिंशतमे चत्वारिंशतमे चतुश्चत्वारिंशतमे अष्टाचत्वारिंशतमे वाजश्च प्रथमश्चाभिजश्च कृतश्च सर्वश्च मूर्धा च व्यष्टियश्चान्त्याजनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ृथ्वाधुमनिष्येमधुवक्ष्यामधुवदिष्यामिदेवेभ्यो वाचमुद्यासकुंसुश्रोषेण्यामनुष्येभ्यस्तम्मादेवाहवन्तशोभागैभिरोऽनुवदन्तु ओम शांति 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 सहस्रशीर्ष पुरुषः सहस्राक्ष सहस्रपाद सभूमिं विश्वतो भूत्वा अत्यधिष्ठद्वशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उदाहृतत्वस्येषानः इदन्नेनातिरोहति एतावानस्य महिमा अतो ज्याजानुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्धौदरैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत् सहस्रादशमे अभि तस्मात् विराणधारित विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषः देवायज्ञमतन्वत सन्तोऽस्यासीराज्यम् ग्रीष्मयुध्वशरद्धभिः सप्तास्यासंवरिधयः सप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं वशं तञ्ज्ञं बर्हिष प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवायदन्त साध्यार्षयश्चये तस्माद्यज्ञात् सर्वहुतः संहृतं वृषराज्यं पशोगुस्तागुश्चक्रेवायव्यानो आरण्याङ्ग्राम्याश्चये तस्माद्यज्ञात् सर्वहुतः ऋतसामानिज्ञरे छन्दागुंसिज्ञरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभजादतः गावो हरिज्ञरे तस्मात् तस्माज्जाता अजावजः यत्पुरुषं यदधुः कृधाव्यकल्पयन् मुखं किमस्य कौ बाहुः कामोरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरूतस्य यद्वैष्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्याम् भूमिरिति सश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् वृषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुयदास्ते धाताभ्रस्ताद्यमुदाजहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अजराय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन्न ते हनाकम् महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् वृषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति मेधसः यो देवेभ्यातपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरुचार्य ब्राह्मये ऋतम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवाः सर्वशे ह्रीश्च ते लक्ष्मीश्च पत्युः
अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा तत्संयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं यजातु भेषजम् शन्नो अस्तु द्विपदे शञ्जुष्पदये ओम शांति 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 सोमपराति यतो निदहाति वेदः सनः परुषदति दुर्गा विश्वानामेव सिन्धुं दुरिताच्चग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः पुष्टपृथ्वी बहुलान उर्वी भवातोकायतनया यशयोः विश्वारिणो दुर्गः जातवेदः सिन्धुर्ननाबादुरितातिपरुषि अग्ने अत्रिमन्मनसा गृणानोऽस्माकं बोध्यमिता तरूणाम् प्रतनादितकुंसहमानमुग्रमग्निगं हुभेम परमात्सधस्तात् सरः परुषत दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताच्चग्निः प्रज्ञोऽध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्जाग्नेरुपं विप्रय स्वा स्वभ्यं च सौभरमायजस्व गोभिर्जुष्टमयजो निषिक्तन्तमेन्द्र विष्णोरणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन्लोक इह मादयन्ताम् कात्यादिराज विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः। समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः अक्षतान् समर्पयामि बलविकरणाय नमः बिल्वदलं समर्पयामि ॐ भवाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतये देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः
महते देवाय नमः भवस्य देवस्य पत्न्यै नमः शर्वस्य देवस्य पत्न्यै नमः ईशानस्य देवस्य पत्न्यै नमः पशुपतेर्देवस्य पत्न्यै नमः रुद्रस्य देवस्य पत्न्यै नमः उग्रस्य देवस्य पत्न्यै नमः भीमस्य देवस्य पत्न्यै नमः महतो देवस्य पत्न्यै नमः निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गद्यो स्थापयति पाणिमन्त्रम् पवित्रम् ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कवर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणिने नमः ॐ खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रुतिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामारये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपानये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमजाय नमः ॐ त्रयीमूर्तये नमः ॐ मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषये नमः ॐ यज्ञमजाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्वनय नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रबद्धाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ अहिर्बुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरशवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पूषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वरहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः उमामहेश्वरस्वामिने नमः नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः दीपं दर्शयामि सर्वभूतदमनाय नमः नैवेद्यम् सत्यं वृत्तेन परिषिञ्चामि उमामहेश्वरस्वामिने नमः नारिकेलसकलसहित अमृतफलान् निवेदयामि अमृतवस्तु अमृतवस्त्रमसि ओं प्राणास्वाहा ओं अपानास्वाहा ओं ध्यानास्वाहा ओं उदानास्वाहा ओं समानास्वाहा मध्यमध्ये पाणिकं समर्पयामि अमृताभिधानमसि उत्तरापोषं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि आचमनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि नीराजनम् ॐ अघोरेभ्योऽथघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः
सम्राजञ्च विराजञ्च अभिश्रीर्याच नो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया भासगुं सृजामसि महेश्वर स्वामी नमः धीराजनन्दरिशयामि धीराजनानन्तरम् आचमनीयम् समर्पयामि ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् मन्त्रपुष्पम् समर्पयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो भक्तम् प्रदक्षिण नमस्कारम् समर्पयामि यस्तु स्मृत्या च नामोक्तदप पूजा क्रियादिषु न्यूनम् सम्पूर्ण धाम्यादि सज्जो वन्दे महेश्वरम् मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् महेश्वर यत्पूजनम् मया देव परिपूर्णम् तदुस्तुते अनेन लघुन्यासपूर्वक रुद्राभिषेचनेन भगवान् सर्वात्मकः श्री उमामहेश्वर सुप्रीणादु భక్తులందరూ కూడా క్షమా ప్రార్థన చెప్పండి కరచరణ కృతం వా కరచరణ కృతం వా కర్మ వాకు కర్మ వాకు కాయజం వా కాయజం వా శ్రవణ నయన జం వా శ్రవణ నయన జం వా మానసం వా మానసం వా అపరాధం అపరాధం విహితం విహితం అవిహితం వా అవిహితం వా సర్వమేతత్ సర్వమేతత్ శమస్వ శమస్వ జయ జయ కరుణాబ్ధే జయ జయ కరుణాబ్ధే శ్రీ మహాదేవ శంభో శ్రీ మహాదేవ శంభో ఓం సూర్య చంద్రాగ్ని నేత్రాయ నమః కైలాసవాసినే అంబికా ప్రాణనాథాయ మహాదేవాయ మంగళం శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం